अथ दशमोऽध्यायः श्रीभगवानुवाच भूय एव महाबाहो शृणु मे परमं वचः यत्तेऽहं प्रियमाणाय वक्ष्यामि हितकाम्यया न मे विदुसुरगणा प्रभवं न महर्षयः अहमादिर्हि देवानां महर्षीणां च सर्वशः यो मां जमनादिं च वेत्ति लोकमहेश्वरम् असम्मूढसमर्थेषु सर्वपापे प्रमुच्यते बुद्धिर्ज्ञानं सम्मोह क्षमा सत्यं दमः शमः सुखं दुःखं भवो भावो भयं च भयमेव च अहिंसा समता तुष्टिः तपोदानं यशो यशः भवन्ति भावा भूतानां मत्त एव पृथग्विधाः महर्षयः स्वप्तपूर्वे चत्वारो मनवस्तथा मद्भावा मानसा जाता येषां लोक इमां प्रजा एतां विभूतिं योगं च मम यो वेत्ति तत्त्वतः सोविकम्पेन योगेन युज्यत्येनात्र संशयः अहं सर्वस्य प्रभवो मत्तः सर्वं प्रवर्तते इति मत्वा भजन्ते मां बुधाभावसमन्विताः मच्चित्ता मदगत्प्राणा बोधयन्तः परस्परम् कथयन्तश्च मां नित्यं तुष्यन्ति च रमन्ति च तेषां सततयुक्तानां भजतां प्रीतिपूर्वकं ददामि बुद्धियोगं तं येन मामुपयान्ति ते तेषामेवानुकम्पार्थम् अहमज्ञानजं तमः नाशयाम्यात्मभावस्तु ज्ञानदीपेन भास्वता अर्जुन उवाच परं ब्रह्म परं धाम पवित्रं परमं भवान् पुरुषं शाश्वतं दिव्यं आदिदेवमजं विभुम् आहुस्त्वां ऋषयः सर्वे देवर्षि नारदस्तथा असितो देवलो व्यासः स्वयं चैव ब्रवीषि मे सर्वमेतद्रतं मन्ये यन्मां वदसि केशव न हि ते भगवन् व्यक्तिं विदुर्देवानदानवा स्वयमेवात्मनात्मानं वेत्थत्वं पुरुषोत्तम भूतभावन भूतेश देवदेव जगत्पते वक्तुर्मर्हस्य शेषेण दिव्यायात्मविभूतयः याभिर्विभूतिभिर्लोकान् इमास्त्वं व्याप्यतिष्ठसि कथं विद्यामहं योगिं त्वां सदा परिचिन्तयन् केषु केषु च भावेषु चिन्त्योऽसि भगवन् मया विस्तरेणात्मनो योगम् विभूतिं च जनार्दन भूयः कथय तृप्तिर्हि शृण्वतो नास्ति मे मृतम् श्रीभगवानुवाच हन्तते कथयिष्यामि दिव्यायात्मविभूतयः प्राधान्यत्य कुरु श्रेष्ठ नास्त्यन्तो विस्तरस्य मे अहमात्मा गुणाकेश सर्वभूताशय स्थितः अहमादिश्च मध्यं च भूतानामन्त एव च आदित्यानाम् अहं विष्णु ज्योतिषां रविरंशुमान् मरीचिर्मरुतामस्मि नक्षत्राणाम् अहं शशि वेदानां सामवेदोऽस्मि देवानामस्मि वासवः इन्द्रियाणां मनश्चास्मि भूतानामस्मि चेतना
रुद्राणां शंकरश्चास्मि, वित्तेषो यक्षरक्षसां वसूनां पावकश्चास्मि, मेरुशिखरिणामहं पुरोधसां च मुख्यं मां विद्धि पार्थ बृहस्पतिं, सेनानीनामहं स्कन्दः सरसामस्मि सागरः, महर्षीणां भृगुरहं गीरामस्मे एकमक्षरं, यज्ञानां जपयज्ञोऽस्मि स्थावराणां हिमालयः, अश्वत्थः सर्ववृक्षाणां देवर्षीणां च नारदः, गन्धर्वाणां चित्ररथः सिद्धानां कपिलो मुनि, उच्चे श्रवसं अश्वानां विद्धि मामृतोद्भवम्, एरावतं गजेन्द्राणां नराणां च नराधिपम्, आयुधानां अहं वज्रं धेनूनामस्मि कामधुक, रजनश्चास्मि कन्दर्पः सर्पाणामस्मि वासुकी, अनन्तश्चास्मि नागानां वरुणो यादसामहं, पितृणामर्यमा चास्मि यमः संयमतामहं, प्रह्लादश्चास्मि दैत्यानां कालः कलयतामहं, मृगाणां च मृगेन्द्रोऽहं वैनतेयश्च पक्षिणां, पवनः पवतामस्मि रामः शस्त्रभृतामहं, जषाणां मकरश्चास्मि श्रोत्सामस्मि जाह्नवी, सर्गाणामादिरन्तश्च मध्यं चेवाहमर्जुन, अध्यात्मविद्या विद्यानां वादः प्रवदतामहम्, अक्षराणामकारोऽस्मि द्वन्द्वः सामासिकस्य च, अहमेवाक्षयः कालो धाताहं विश्वतो मुखः, मृत्युसर्वहरश्चाहम् उद्भवश्च भविष्यतां, कीर्तिश्रीर्वाक्च नारीणां स्मृतिर्मेधा धृतिः क्षमा, बृहत्साम तथा साम्नां गायत्री छन्दसामहं, मासानां मार्गशीर्षोऽहं ऋतूनां कुसुमाकर, द्यूतं चलयतामस्मि तेजस्तेजस्विनामहं, जयोऽस्मि व्यवसायोऽस्मि सत्त्वं सत्त्ववतामहं, वृष्णीनां वासुदेवोऽस्मि पाण्डवानां धनञ्जयः, मुनीनामप्यहं व्यासः कवीनाम् उशनाकविः, दण्डोदमयतामस्मि नीतिरस्मि जिगीषतां, मौनं चैवास्मि गुह्यानां ज्ञानं ज्ञानवतामहं, यच्चापि सर्वभूतानां बीजं तदहमर्जुन, न तदस्ति विना यत्स्यान् मया भूतं चराचरम्, नान्तोऽस्ति मम दिव्यानां विभूतीनां परन्तप, एष तु देशतः प्रोक्तो विभूतेर्विस्तरो मया, यद्यद्विभूतिमत्सत्त्वं श्रीमदूर्जितमेव वा, तत्तदेवावगच्छत्वं मम तेजोऽंशसम्भवम्, अत्वा बहुनेतेन किं ज्ञातेन तवार्जुन, विष्टभ्याहमिदं कृत्स्नम् एकांशेन स्थितो जगत्। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे विभूतियोगो नाम दशमोऽध्यायः।